ॐ श्री गणेशाय नमः। श्री आदित्याय नमः। आदित्यद्वादशनामस्तोत्रम्। एकचक्ररथो यस्य दिव्यः कनकभूषणः समे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरम्। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः। पञ्चमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदस्वश्च अष्टमं तु विभावसुः। नवमं दिनकृत्प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्ररथो यस्य दिव्यः कनकभूषणः समे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरम्। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः। पञ्चमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदस्वश्च अष्टमं तु विभावसुः। नवमं दिनकृत्प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्ररथो यस्य दिव्यः कनकभूषणः समे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरम्। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः। पञ्चमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदस्वश्च अष्टमं तु विभावसुः। नवमं दिनकृत्प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्ररथो यस्य दिव्यः कनकभूषणः समे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरम्। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः। पञ्चमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः। सप्तमं हरिदस्वश्च अष्टमं तु विभावसुः। नवमं दिनकृत्प्रोक्तं दशमं द्वादशात्मकः। एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातः काले पठेन्नरः। दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्ररथो यस्य दिव्यः कनकभूषणः समे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः। तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरम्। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः। तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः। पञ्चमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः। सप्तमं हरिदस्वश्च अष्टमं तु विभावसुः। नवमं दिनकृत्प्रोक्तं दशमं द्वादशात्मकः। एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातः काले पठेन्नरः। दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्ररथो यस्य दिव्यः कनकभूषणः समे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः। तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरम्। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः। तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः। पञ्चमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः। सप्तमं हरिदस्वश्च अष्टमं तु विभावसुः। नवमं दिनकृत्प्रोक्तं दशमं द्वादशात्मकः। एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातः काले पठेन्नरः। दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्ररथो यस्य दिव्यः कनकभूषणः समे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः। तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरम्। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः। तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः। पञ्चमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः। सप्तमं हरिदस्वश्च अष्टमं तु विभावसुः। नवमं दिनकृत्प्रोक्तं दशमं द्वादशात्मकः। एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातः काले पठेन्नरः। दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्ररथो यस्य दिव्यः कनकभूषणः समे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः। तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरम्। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः। तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः। पञ्चमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः। सप्तमं हरिदस्वश्च अष्टमं तु विभावसुः। नवमं दिनकृत्प्रोक्तं दशमं द्वादशात्मकः। एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातः काले पठेन्नरः। दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्ररथो यस्य दिव्यः कनकभूषणः। समे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः। तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरम्। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः। तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः। पञ्चमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः। सप्तमं हरिदस्वश्च अष्टमं तु विभावसुः। नवमं दिनकृत्प्रोक्तं दशमं द्वादशात्मकः। एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातः काले पठेन्नरः। दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्ररथो यस्य दिव्यः कनकभूषणः। समे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः। तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरम्। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः। तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः। पञ्चमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः। सप्तमं हरिदस्वश्च अष्टमं तु विभावसुः। नवमं दिनकृत्प्रोक्तं दशमं द्वादशात्मकः। एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातः काले पठेन्नरः। दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्ररथो यस्य दिव्यः कनकभूषणः। समे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः। तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरम्। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः। तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः। पञ्चमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः। सप्तमं हरिदस्वश्च अष्टमं तु विभावसुः। नवमं दिनकृत्प्रोक्तं दशमं द्वादशात्मकः। एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातःकाले पठेन्नरः। दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति।